कृष्ण तस्मै नमस्ते। कृष्णा गुरुवायुरप्पा चरणम्। जन्मादो कर्मणामस्फुटमिह गुणदोषादिकं वानयस्मन् लोकानामुदये य स्वयमनुभजते तानि मायानुसारी विप्रशक्तिरूपो विचकुपकुदर रूपोपभात्युत्पुदात्मा तस्मै कैवल्यताम्ने पररस परिपूर्णाय विष्णो नमस्ते। कृष्णा गुरुवायुरप्पा चरणम्। नो तिर्यञ्चं न मत्यं न च सुरमसुरं न स्त्रियं नो पुमांसम् न द्रव्यं कर्म जातिं गुणमपि सदसत् वाबिते रूपमाहुः शिष्टं यत्स्यान्निरेषेत सदि निगमसदे लक्षणावृत्तितस्तत् कृष्णेणा वेद्यमानं परमसुगमयम् आदि तस्मै नमस्ते। कृष्णा गुरुवायुरप्पा चरणम्। मायायां पिम्बिदस्त्वं सृजसि महदहङ्कार तन्मात्रभेदै भूतग्रामेन्द्रियात्यैरवि सकल जगत् स्वप्नसङ्कल्पकल्पम् भूयः संहृत्य सर्वं कमडयिव भवतन्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि विधिमिरो पासि तस्मै नमस्ते। कृष्णा गुरुवायुरप्पा चरणम्। सप्त ब्रह्मेति कर्मेत्यनुरिति भगवन् कालयित्यालपन्ति त्वामेकं विश्वहेतुं सकलमयदया सर्वदा कल्प्यमानम् वेदान्तैर्यत्तु गीतं पुरुषपरसिदात् माभिदं तत्तु तत्त्वम् प्रेक्ष्मा मात्रेण मूल प्रकृति विकृतिकृत् कृष्ण तस्मै नमस्ते। कृष्णा गुरुवायुरप्पा चरणम्। सत्त्वेनासक्तया वा न च खलु सदा सत्त्वेन निर्वास्य रूपा तत्ते या सावविद्या गुणपणिमदिवत् विश्वदृश्यावभासम् विद्यात्वं सैव याता श्रुतिवचनलभैर् यत्कृपास्यन्दलाभे संसारारण्यसन्ध्या दृढपरशुताम् येदि तस्मै नमस्ते। कृष्णा गुरुवायुरप्पा चरणम्। भूषासु स्वर्णभक्त्वा जगति कडचरा बाधिके मृत्तिकाभत् तत्त्वे सञ्चित्यमाने स्फुरति तदनुदात् यत्विधेयं बभुस्ते स्वप्नप्रष्टुप्रबोधेदिमिरलयविदो जीर्णरज्ञोच्चयत्वत् विद्यालाभे तदैव स्फुटमभिगसेत् कृष्ण तस्मै नमस्ते। कृष्णा गुरुवायुरप्पा चरणम्। यत्विद्योदेदि सूर्योदगदि सदगनो भाति वायुस्तदान्ये यत्पीता पद्मजात्या पुनरुसितफली अहारन्तेऽनुकालम् येनैवारोपिता प्राङ्निजपदमपि ते स्याविदाराच्च पश्चात् तस्मै विश्वं नियन्त्रे वयमभिपवते कृष्ण कुर्म प्रणामम्। कृष्णा गुरुवायुरप्पा चरणम्। त्रैलोक्यं पावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवास्यम् त्रिसानामैक्यरूपं त्रिभिरभिनिगमैः
गीयमानस्वरूपम् तिस्रो वस्ताभि